आज आपके सभी शत्रुओं का अंत एक ही बार में हो जाएगा, क्योंकि शास्त्रों से लिया गया आज मैं उस मंत्र को आपके समक्ष एक छोटी सी साधना के माध्यम से प्रस्तुत करने जा रहा हूं, जिस मंत्र साधना में शामिल होकर आप उन सभी दुष्ट शत्रुओं से मुक्त हो सकते हैं जो शत्रु आपको बिना वजह दुख देने और परेशान करने का कार्य किया करता है। बेईमानी करके आपका बहुमूल्य चीज अपने कब्जे में कर लिया है, आपको बर्बाद करने और प्राण लेने की इच्छा रखता है। उन सभी दुष्ट शत्रुओं के लिए गणेश जी का यह मंत्र महाघातक साबित होगा भक्तों, क्योंकि शास्त्रों में बताया गया है कि जो भी भक्त जीवन भर शत्रु बाधा से मुक्त रहना चाहते हैं वो इस मंत्र को 11 से 108 दिन तक नित्य दिन एक माला जाप करें या मंत्र उच्चारण पाठ को श्रवण करें। लेकिन मंत्र उच्चारण पाठ को श्रवण करते समय इतना जरूर करें, सुनते समय विघ्नहर्ता गणेश जी का ध्यान करते हुए जीवन भर सभी प्रकार के शत्रु बाधा से मुक्त रखने और सभी मनोकामनाओं को पूर्ण करने की विनती भगवान गणेश जी से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। मंत्र पाठ खत्म होते ही आपके सभी शत्रुओं का अंत होने लगेगा भक्तों। ये मंत्र आपके सभी दुष्ट शत्रुओं के लिए महाघातक साबित होगा, इसलिए मंत्र उच्चारण पाठ को सच्ची श्रद्धा भाव से पूरा श्रवण करें और अपनी अर्जी कमेंट बॉक्स में लिखने का प्रयास जरूर करें। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः।
राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः।
राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजः सत्त्व तमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखीन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः पासां कुशधरः पातु रजसत्त्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः।
राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः पासां कुशधरः पातु रजसत्वतमस्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन् ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा। ॐ गं गणपतये नमः। राक्षसासुरवेताल ग्रहभूत पिशाचितः पासां कुशधरः पातु रजसत्वतमस्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ श्रीं गं सौम्याय गणपतये शत्रुमर्दनाय स्वाहा।
अगर आपको ये मंत्र लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए गणेश जी पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर इस मंत्र उच्चारण पाठ को पूरा जरूर सुनें। भगवान गणेश आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगे भक्तों।